अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वा नरीमत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यमक्षय्यं परमं शिवम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विभस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पालिकहस्तिभिः येष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनधक्कालो यमः सोमो यमापतिः पितरो वसवस्ताद्याज्यश्विनो मरुतो मनुः वायुर्वह्निपतया प्राणस्तुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगपूषा बृहस्पतिमान् सुवर्णसर्जोभानुर्हिरण्यरेता दिवाकरः हरिदस्वसहस्राक्षिः सप्तशक्तिर्मरीचिमान् हिरण्योन्मदनः शम्भुस्पष्टा माताङ्गांशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोऽधिके पुत्रः शङ्कः शिशिरनाशनः व्योमनाथस्तमो भेदी रुद्यधुसामपारकः धनवृष्टिरपां वित्रो विन्ध्यवीथीप्लवङ्गमः आतपीमण्डली मृत्युपिङ्गलः सर्वतापनः कविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः नक्षत्रताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायाज्ञवचसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः नमोऽग्नाय हिमग्नाय शत्रुघ्नायात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तथैव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गवस्तिभिः एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्चक्रतपश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविप्रभुः येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयश्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं त्यक्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यथावशम् एतत् श्रुत्वा महातेजा शतशोको भवत्तदा धारयामास सुप्रीतो राघवप्रियतात्मवान् आदित्यं प्रेक्ष्य यत्त्वादो परं हर्षमवाप्तवान् त्रिजा
Do you mind sitting there? Do you mind sitting there? I can see that. वेदा
ज्वालमा
परमं पदम् पर्याप्त्यानन्तरायाय सर्वस्तोमोतिरात्र उत्तममहद्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति। ॐ शान्तिः शान्तिः शान्तिः। हिरण्यवर्णां हरिणीं सुवर्णरजतस्तजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनकगामिनीं यस्यां हिरण्यं विद्येयं कामस्त्वं पुरुषानहम् अश्वपूर्वामलमध्याम् हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्माधेवीर्युषताम् आंसोऽस्मिनां हिरण्यप्राकारामात्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां वाण्योपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीं मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोतबिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च भाज्या लक्ष्मीः उपैतु मां देव सकर्कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाण्यन्नुत मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टां कलीषिणीम् ईश्वरीं सर्वभूतानां वाणियोपह्वये श्रियं मनसः काममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रीश्रेयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दम श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्फुटं सुस्निग्धालिशिक्लीदवसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करिणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तामावः जातवेदो लक्ष्मीमनकगामिनीं यस्यां हिरण्यं प्रभूतं कामो दास्योऽस्मान् विधेयं पुरुषानहम्
अग्निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु ते वैनतेय सोमं विवसोमं विवपुत्रः सोमं जनस्य सोमिनो वह्यं ददाति सोमिनि न क्रोधो न च मात्सर्यं न लोभो न सुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवो अभ्रस्य विद्युतः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायदाक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायदाक्षि गम्भीरवस्तनाभिस्तनभरणमिता सुपुरवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुन्तैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गनाथेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौवासमभेदिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां वदेहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके देवी नारायणि नमोस्तुते ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थे देव्यमन्नादमन्नाध्यायादते आयन्नो वृष्टिरक्षमीदसन्मातरं पुनः पितरं च प्रयन्सुवः त्रियं श्रद्धामविराजति वाक्पदङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादमान्यन्तश्चरति रोचन व्यत्यन्महिषस्तुवः यद्वावृद्धपरोमन्युभायदवत्य सुकल्पमग्ने तत्तव पुरस्तो दीपयामसि यत्ते मन्यपरोक्तस्य पृथिवीमनुतर्पसे आदित्याविस्ते तद्धेवा वसवस्य समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसविदुणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी तदने सत्यायने सीत समुद्रपती सावित्री घनो देवी पञ्चमी मयीधरणी महोद्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्यापिनी सुरसिदलिता वायुमती जलशयनी श्रियङ्काया सत्यं सौपरिमेदिनी प्रोसरिधर्गङ्गाया विष्णुपत्नी महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् ॐ धनुर्धरायै विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात् ॐ धनुर्धरायै विद्महे सर्वसिद्धे च धीमहि तन्नो धरा प्रचोदयात्
should not drop this off. ఓం సహనావతు సహనౌ భునక్తు సహ వీర్యం కరవావహై తేజస్వినావధీతమస్తు మా విద్విషావహై. ఓం శాంతి శాంతి శాంతి. ఓం అహపురుషో హవై నారాయణో కామయత ప్రజా సృజేతి. నిష్కల